हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यासविरचिता महाभारतान्तर्गत विष्णुसहस्रनामस्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड् समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्य मध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु एत अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानम् अस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యుల గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి, వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణ. యజ్ఞయుజ్యో మహేజ్యేష్ట క్రతుః సత్రం సతాంగతిః సర్వదర్శి విముక్తాత్మ సర్వజ్ఞో జ్ఞానముత్తమం इति वयं प्रायः 48तमश्लोके पठितवन्तः। यज्ञः इत्युक्ते यज्ञस्वरूपः इति, युज्यः इत्युक्ते पूजार्हः इति, आराधनार्हः इति, महेज्यः इत्युक्ते मोक्षप्रदाता इति, क्रतुः इत्युक्ते एकं तत्र यज्ञं तत्र कर्तुं यत्किमपि स्तम्भं स्थापयित्वा यदि यज्ञं कुर्वन्ति तस्य नाम क्रतुः। यूपस्तम्भम् इति वदामः। क्रतुः यत्र भवति तत्र यूपस्तम्भः एकः भवति। सः स्तम्भः एव धर्मं तत्र सूचयति इति एकं स्तम्भं स्थापयन्ति। ओके, वयं कदाचित् पठितवन्तः सः स्तम्भः अपि एषः एव इत्यपि वयं पठितवन्तः। ओके, यत्र स्तम्भं स्थापयित्वा यज्ञं वा यागं वा भवति तस्य नाम क्रतुः इति। ओके, भवन्तः सर्वे म्यूट् कुर्वन्तु। कुतः इति न जानामि, बहु डिस्टर्बेन्स् आगच्छति। उषा इति तदभवत्। अनन्तरं सत्रम्, ओके, सत्र पश्यतु, अत्र सज्जनान् त्रान्ते त्रायति रक्षति। वस्तुतः सत्रम् इति शब्दस्य अपि 12 सत्राणि पूर्वं सुखमहर्षिः कारितवान् इति तत्र अरण्येषु वनेषु इति प्राचीनकाले अस्माकं महाभारतस्य आरम्भसमये तदपि वदन्ति स्म। ओके, सत्रम् इति एकः अर्थः, तस्यापि एकः क्रतुः इति एव अर्थः। किन्तु अत्र विचित्रम् अन्यदेकमपि अर्थम् उक्तवन्तः। सत्पुरुषान् त्रायति, सज्जनान् रक्षति इति सत्रम्। वयं मन्त्रम् इति पठितवन्तः। ये मननं कुर्वन्ति तं त्रायति इति मन्त्रम्। मन्त्रशब्दस्य कः अर्थः? नित्यं ये मननं, तदेव नाम मननं कुर्वन्ति स्मरन्ति तं रक्षति। त्रायति इत्युक्ते रक्षति, तं रक्षति इति मन्त्रम्। सत्रम् इत्युक्ते सज्जनान् रक्षति इति सत्रम् इति एकः विशेषः अर्थः अत्र अस्ति।
Okay? मन्यम् ओके मन्यम् Ah, क्रतुः सतं वा क्रतुः सत्रं वा तदेव पदं किल सत्रं तत् तदेव सत्रम् इति अत्र अस्ति क्रतुः क्रतुः सतम् इति क्रतुः सतम् सतम् इति इति अत्र अस्ति प्रिण्ट् वा किं वा इति सतम् अन्यं भवतां समीपे किमस्ति पश्यन्तु सत्रम् इत्येव अत्रापि अस्ति मम समीपे अन्येपि एकवारं पश्यन्तु वस्तुतः सतम् इत्यत्र अर्थः न भवति సాకి సావత్ సత్రమేవ మహా సాకి సావత్తు తాకి రావత్తు సున్నా సావత్ ఉంది అంటే క్రతుః విసర్గలో ఒక సా పోయింది ఒక సా ఉంది అదే అదే క్రతు క్రతు సత్రం క్రతుః బుక్ ప్రింట్ తమ్ ఇతి అస్తి త్రం చేంజ్ త్రం ఉండాలి త్రం ఉండాలి తం కాదు ఒకవేళ శకారం అయితే పోయి శతం అనుకోవచ్చు ఏదో పోయి 100 క్రతువులు అని అనుకోవచ్చు అది కూడా కాదుగా మరి శతం అంటే ఈశా రాయం కదా అవును అవును అత శతం అలా ఇక్కడ అర్థమైతే అతది నాగచ్చతి క్రతుః సత్రం ఓకే అపిచ ఇది వ్యయనామాలు కనుక రెండు నామాలు విడివిడిగా నామాలు అక్కడ అస్తి ఇది చింతనే ఓకే సతాం గతిః సజ్జనానాం మార్గః ఏషః ఇది అపిచ సర్వదర్శి సమస్త ప్రాణీః స్వస్వ కార్యా तेषां कार्याणि सर्वाणि पश्यति विमुक्तात्मा संसारबन्धात् मुक्तः आत्मा सर्वज्ञः सर्वं जानाति ओके ज्ञानम् उत्तमं सर्वोत्तम ज्ञान स्वरूपः इति वयं पूर्वं पठितवन्तः अद्य नूतनः श्लोकः सुव्रत सुमुखः सूक्ष्मः सुघोषः सुखद सुहृत् मनोहरोचित क्रोधः वीरबाहुर्विदारणः गच्छामि वा अग्रे 48 इस् इट् क्लियर् स्पष्टमस्ति वा अस्तु सुव्रतः ओके अत्र व्रतः इत्युक्ते किम् आचरणम् ओके ओके स्वच्छ आचरणम् अस्ति इति सुव्रतः इति सुमुखः ओके तस्य मुखं स्वच्छमस्ति इत्युक्ते प्रसन्न मुखम् अस्ति इति सुघोषः घोषशब्दस्य कण्ठस्वरः इति अर्थः अस्ति ओके उत्तमः कण्ठस्वरः कण्ठशब्दः इति अर्थः सुघोषः तत्पूर्वं सूक्ष्मः इति अस्ति सूक्ष्मः इत्युक्ते अणुस्वरूपः सूक्ष्माति सूक्ष्मं स्थूलः इत्युक्ते वयं द्रष्टुं शक्नुमः इति सूक्ष्मः इत्युक्ते द्रष्टुं शक्नुमः किन्तु अत्यन्तं लघु इति एवं अणुस्वरूपः इति ओके सुखदः दः इत्यत्र वयं पुनः पूर्वम् अर्थद्वयं दृष्टवन्तः अत्र ददाति इति अर्थं वयं स्वीकुर्मः सुखं ददाति इति कस्य कृते ददाति सर्वेषां न भक्तानां ओके कृते भक्तेभ्यः सुखं ददाति सुखजीवनं ददाति इति सुखदः सुहृत् पश्यतु ये उत्तमः शब्दः मित्रम् इति अर्थे वयं सुहृत् इति वदामः ओके सः मम सखा सा मम सखी इत्यत्र सः मम सुहृत् इति वक्तुं शक्यते ओके सुहृत् इति शब्दस्य संस्कृते कः अर्थः इति पश्यन्तु विशेष अर्थः अस्ति अत्यन्तम् उत्तमः अर्थः अस्ति कः अस्ति यः प्रत्युपकारं विना सहायं करोति सः सुहृत् सुहृत् शब्दस्य प्रत्युपकारम् अनपेक्ष्य प्रत्युपकारं न आशां करोति ओके न अपेक्षते सः सुहृत् प्रत्युपकारं विना यः सहायं करोति सः सुहृत् ओके मनोहरः इत्युक्ते मनः हरति इत्युक्ते मनसः आनन्दं ददाति
మనస్సు దోచేవాడు అంటే అర్థం ఏంటండి? మన మనసు కావలసిన వాళ్ళే కదా దోచుకుంటారు, కాదు అక్కలేని వాళ్ళు ఎందుకండి? అతః మనోహరః इति शब्दस्य कः अर्थः? तत्रापि मनसः आनन्दं ददाति इति। ओके, मनोहरः। जितक्रोधः इत्युक्ते क्रोधं जितवान्। ओके, अत्र क्रोधस्य सः जितवान् इत्युक्ते कः अर्थः? क्रोधं तस्य अधीने अस्ति। अतः श्रीरामायणे वदन्ति श्रीरामस्य कोपः सः स्वीकृतवान्, ओके, आनायितवान् कोपं, तस्य कोपः न आगच्छति, सः ఆనాయతి అంటే ఆయన కోపం తెచ్చుకుంటాడు, ఆయనకి రాదు. అతః జిత, ఇక్కడ కోపడకపోతే పనవదు ఇది. కదాచిత్ మాతాపుత్రాణం విషయే ఏవం మాత అపి చ బాలానాం, అపత్యం అంటే పిల్లలు, సంతానస్య విషయ వదంతి. మాత కోపం తత్ర తస్యః కోపः न आगच्छति, सा कोपम् आनयति इति। किमर्थम् इत्युक्ते यदि इदानीं कोपं कृत्वा यदि तं ताडयति अथवा न निन्दनं करोति चेत् बालः तत्र इतोपि दुष्टः भविष्यति इति माता कोपं करोति। कदाचित् मातृप्रेम मातृवात्सल्यस्य विषये अपि कदाचित् वदन्ति। ओके, जितक्रोधः इत्युक्ते क्रोधं जितवान् इत्युक्ते कः अर्थः? क्रोधः तस्य अधीने भवति इति। वीरबाहुः, ओके, वीरबाहुः इत्युक्ते सः शत्रूणां संहरणार्थं यावत् बाहुबलम् आवश्यकं तावत् बाहुबलं तस्य अस्ति। ओके, वीरबाहुः इत्युक्ते तस्य बाहुभ्यां तत्र वीरत्वम् इत्युक्ते शक्तिः बहु अस्ति इति वीरबाहुः। विदारणः, किल, विदारणः इत्युक्ते अधर्मं विदारति, विदीर्यते इति क्रियापदम्। विदारणम् అంటే చీల్చివేయడం। ఓకే, एवं पत्रं वृक्षस्य विदारणं करोति, वृक्षान् చీల్చేయడం ఇది ఖండయతి इति अर्थः। इत्युक्ते अधर्मं विदार्यते, अधर्माన్ని చీల్చేవాడు। ఓకే, इति अर्थः। ओके, ओके, स्पष्टं वा? अवगतं सर्वेषां? सुव्रतः, ओके, इत्युक्ते सत् प्रवर्तकः, सुमुखः, प्रसन्नमुखम् अस्ति भगवतः, सुखदः, भक्तेभ्यः सुखं ददाति, सुहृत्, प्रत्युपकारम् अनपेक्ष्य సహాయం కరోతి, ఉపకారం కరోతి భగవాన్। ఓకే, అంటే ఫలాపేక్ష లేకుండా అని కూడా అనొచ్చా మేడం? ఫలాపేక్ష समयते तदेव फलापेक्षा इत्युक्ते कृतस्य कार्यस्य फलमिति अर्थः, तथा नास्ति। सः यदि सहायं करोति, इदानीम् अहम् एतस्य कृते सहायं करोमि, किमर्थं करोमि? श्वः सः किमपि मम कृते सः प्रत्युपकारं करोति किल इति अपेक्षां कृत्वा सहायं करोति चेत् तद्भिन्नं। भगवान् यदि सुहृत् इति शब्दस्य अर्थः तदा अपेक्षां किमपि न करोति। इदानीं तस्य सहायम् आवश्यकम्, अतः तस्य कृते सहायं करोमि इति करोति, किमपि प्रत्युपकारं न अपेक्षते इति सुहृत् शब्दस्य अर्थः। भगवान् अपि तादृशस्वरूपः। फलापेक्षा भिन्नं, वयं यत् कार्यं कुर्मः तस्य रिसल्ट् इति किल। इदानीं कस्यचित् धनम् आवश्यकम्, अस्तु इदानीं तस्मै धनं ददामि चेत् श्वः मम कृते पुनः ददाति, अथवा मम कृते अन्यत् किमपि आवश्यकं चेत् अहं प्रष्टुं शक्नोमि इति पूर्वमेव आलोच्य यदि करोति तर्हि उपकार अपेक्षा इति किल, तत् सुहृत्। मनोहरः इत्युक्ते मनसः आनन्दं ददाति। ओके, मनसः तत्र హృతవాన్ ఇది మనసులను హరించేవాడు,
इत्युक्ते आनन्देन पूरितवान् इति। जितक्रोधः, क्रोधं जयति। वीरबाहुः इत्युक्ते यावत् शक्तिमत् बाहुः अस्ति इति। विदारणः, अधार्मिकान् विदार्यते। ओके, ये धर्मं न पालयन्ति तान् एषः तत्र विदार्यते, तेषां तत्र खण्डनं करोति। ओके, వాళ్ళని చీల్చి వేసేస్తాడు ఇది అర్థः అत्र। ओके, स्वापनः। ओके, अग्रे गच्छामि वा? सर्वे शृण्वन्ति वा अत्र? ओके, स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। पश्यतु, स्वापनः। स्वापनः इत्युक्ते किम्? इत्युक्ते निद्रां कारयति इति अर्थः। कः? भगवान् निद्रां कारयति। भगवान् कथं निद्रां कारयति इत्युक्ते ये अज्ञानं तस्य भगवान् एकं माया कृत्वा जनानाम् उपरि स्थापयति। इत्युक्ते सर्वानपि अज्ञाने स्थापयति। किमर्थं स्थापयति? ततः जनाः ज्ञानं सम्पादयितुं प्रयत्नं कुर्वन्तु इति, किल? इदानीं यदि एतत् सर्वं यत् प्रचलति, एतत् सर्वं प्रपञ्चं सर्वमपि यदि अज्ञानम् इति यदि चिन्तयामः, अत्र ज्ञानं कुत्र अस्ति? भगवतः स्थाने ज्ञानम् अस्ति इति भगवन्तं ज्ञातुं ये प्रयत्नं कुर्वन्ति, ओके, ते प्रयत्नं कुर्वन्ति। ये प्रयत्नं न कुर्वन्ति तेषां कृते ते अज्ञाने एव तिष्ठन्तु इति వాళ్ళను పడుకోబెట్టేస్తాడు ఈయన। ఓకే, ప్రజాః స్వమాయయా ఆత్మజ్ఞాన శూన్యాన్ కరోతి। ఆత్మజ్ఞాన శూన్యాన్ భగవాన్ एव करोति। पश्यतु, आत्मज्ञानं किमर्थं नास्ति इत्युक्ते तदपि भगवान् एव करोति। आत्मज्ञान शून्यम् अपि भगवान् एव करोति, किन्तु अस्माकं प्रयत्नः भवतु आत्मज्ञानं ज्ञातुं सम्पादयितुं। यदि आत्मज्ञानं सम्पादयितुं वयं किञ्चित् प्रयत्नं कुर्मः तर्हि सः करोति, नो चेत् अज्ञाने एव अस्मान् भगवान् स्थापयति। स्पष्टं? स्वापनं, सामान्यतया स्वापनम् इत्युक्ते पडुकोबेट्टडम् इति अर्थः। स्वापयति इति क्रियापदम्। ओके, ओके, प्रजाः स्वमायया ओके आत्मज्ञान शून्यान् करोति। स्पष्टं? स्ववशः इत्युक्ते सः स्वयं स्वतन्त्रः अस्ति। व्यापी इत्युक्ते आकाशः इव सर्वव्यापी, सर्वत्र व्याप्तः अस्ति। ओके, नैकात्मा इत्युक्ते न एक आत्मा इत्युक्ते कः अर्थः? अनेक आत्मा, आत्मानः। अनेक आत्मानः इत्युक्ते बहु स्वरूपाः सन्ति, एकमेव न, भगवतः बहु अवताराः सन्ति इति। नैककर्मकृत्, नैकात्मा इत्युक्ते किं चिन्तितवन्तः? बहवः आत्मानः सन्ति। ओके, न एक नैक। अत्र पुनः नैककर्मकृत् इत्युक्ते न एक कर्म, बहुषु कर्मसु सः भवति। ओके, बहूनि कार्याणि सः करोति, अतः सः नैककर्मकृत्। ओके, न एककर्मकृत् इति अत्र तत्र अर्थः। ओके, बहु कर्माणि करोति इति। ओके, वत्सलः, वत्सलः भक्तवत्सलः इति। वत्सलः इत्युक्ते भक्तानाम् उपरि इत्युक्ते भक्तेषु ओके वात्सल्येन भवति, प्रेमा भवति, प्रेमां दर्शयति, प्रीतिं दर्शयति। कस्य उपरि? भक्तानाम् उपरि। केषु प्रीतिः भवति? भक्तेषु।
ओके ये भक्ताः सन्ति ओके तेषु तस्य प्रीतिः भवति वत्सलः भवति वत्सी वत्सा इति शब्दस्य एकवारं वत्सरो इति एकं प्रथमम् एकमस्ति पश्यतु वत्सला बिफोर् द्वयमपि अस्ति वत्सलः इति एकः शब्दः वत्सी इति एकः शब्दः न अंतक मुंदु यस् सत्यं सत्यं वत्सरः रैट् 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 गतं यस् वत्सरः वत्सरः इत्युक्ते वयं पूर्वं संवत्सरः इति शब्दमपि पठितवन्तः ओके संवत्सरः इत्युक्ते किम् इति चिन्तितवन्तः प्राणयः सर्वे भूताः सर्वाणि भूतानि एकत्र सुरक्षितं तिष्ठन्ति इति संवत्सरशब्दस्य अर्थः अत्रापि वत्सरः इति शब्दस्य भूतयः सर्वे एकत्र तिष्ठन्ति इति अर्थः तावदेव ओके एकत्र वसन्ति इति वत्सरः ओके तत्र एकत्र वसन्ति इत्युक्ते कुत्र वसन्ति भगवतः स्थाने वसन्ति तत् स्थानं भगवान् एव सः एव तत् स्थानं तस्मिन्नेव तत्र सर्वे तत्र भूतयः सर्वेपि तस्मिन् भवन्ति ओके प्राणिनः सर्वेपि तस्मिन् भवन्ति इति वत्सरः यस् अनन्तरं वत्सलः भक्तानाम् उपरि वात्सल्यं दर्शयति इति वत्सी वत्सा इति शब्दस्य गोः पुत्रः और पुत्र आवु दूड वत्सा अन्ते दूड इति अर्थः संस्कृते प्रीत्या अस्माकं कालिदासस्य क्षम्यतां काव्येषु अस्मात् दृश्यते वत्सा इति संबोधनम् ओके वत्सा वत्सः इति पुंलिङ्गे अस्ति वत्सा इति स्त्रीलिङ्गे अपि अस्ति ओके यदि ज्येष्ठाः वदन्ति सामान्यतया दोर्बल प्रभाकर शर्माणां सम्भाषणे तत्र श्रूयते वत्से इति सम्बोधनं कुर्वन्ति ओके महिला बालिकाः उद्दिश्य बालकः इत्युक्ते वत्सा इति ओके अत्यन्तं प्रीतिः यत्र भवति वत्सः इत्युक्ते पुत्रसमानः इति अर्थः ओके ఇంకా పిల్లవాడు బిడ్డ ఇటువంటి అర్థాలు ఉంటాయి అత్ర గో వత్సి ఇత్యుక్తే గోవత్సః इति वदन्ति गोवत्सान् रक्षितवान् इति वत्सी इति वदन्ति अत्र वत्सः इति शब्दस्य गोः वत्सः गोः सन्तानं वत्सः वत्सी इत्युक्ते वत्सानां संरक्षकः स्पष्टं गोवत्सानां रक्षकः आవుదూడలను రక్షించినవాడు अतः वत्सी इति शब्दः यः वत्सान् रक्षति सः वत्सी इति रूपम् ओके रत्नगर्भः रत्नगर्भः इत्युक्ते वयं जानीमः समुद्रः ओके समुद्रे तत्र रत्नाः अपि भवन्ति तिमिङ्गलाः अपि भवन्ति किल तत्र अतः रत्नाः रत्नानि गर्भे सन्ति इति रत्नगर्भः ओके समुद्रः इति वक्तुं समुद्रस्वरूपः भगवान् ओके कदाचित् भारतदेशस्यापि रत्नगर्भ इति नाम अस्ति अस्माकं देशस्यापि नाम रत्नगर्भ इत्यपि नाम अस्ति ओके धनेश्वरः इत्युक्ते धनानाम् ईश्वरः धनस्य ईश्वरः इत्युक्ते धनस्य प्रभुः धनेश्वरः ओके एतावता ज्ञातम् ईशः इत्युक्ते प्रभुः इति ओके इति कश्चन अर्थः अस्ति अतः धनेश्वरः इत्युक्ते धनस्य ईश्वरः इत्युक्ते धनस्य प्रभुः इत्युक्ते धनम् एतस्य अधीने भवति इति धनेश्वरः मरि धनाधिपति कुबेरः किल अन्ते कुबेरः अपि एतस्य अधीने भवति इति अर्थः अन्ते कदलीं यदि वयं धनाधिपति कुबेरः इति चिन्तयामः तर्हि कुबेरः अपि एतस्य अधीने एव अस्ति इति ओके स्पष्टं वा स्वापनः स्वमायया प्रजान् आत्मज्ञानशून्यान् करोति अतः स्वापनः ओके स्ववशः स्वतन्त्रः सर्वं तस्य वशे भवति अतः सः
स्वतन्त्रः व्यापी आकाशः इव सर्वव्यापी इत्युक्ते पश्यतु आकाशस्य एकस्य एव परिमितिः नास्ति ओके इदानीं वायुः अग्निः इत्यादिकं यदि पश्यामः कुत्र एकत्र एव भवति तत् दृश्यते कुतः आगच्छति इति दृश्यते आकाशस्य दर्शनमेव न भवति किल दर्शनम् इत्युक्ते कुत्र उद्भूतं कियत्पर्यन्तम् अस्ति तस्य आदि अन्तं न जानीमः किन्तु वायुः अग्निः इत्यादिषु आदि अन्तं कदाचित् अनुभूतिः अपि अस्ति अन्यूनं वायुः अनुभूत्या वा वयं जानीमः ओके किन्तु आकाशस्य अनुभूतिः नास्ति स्पर्शः नास्ति दर्शनमेव तस्य दर्शनमपि आदि अन्तं न जानीमः अतः व्याप्तिः इति आकाशेन सह एते भगवतः आकाशसदृशः इति तेन सह कंपेयर करोतु इत्युक्ते साम्यं दर्शयति स्पष्टं वा पंचभूतेषु आकाशम् अग्नि वायु जलम् इत्यादिकम् अस्ति किल पंचभूतानि इति तेषु आकाशः सर्वव्यापी ओके अन्ये चत्वारि अपि अस्माकम् अनुभूत्यां वयं ज्ञातुं शक्नुमः आकाशस्य अनुभूतिः नास्ति इत्युक्ते कदाचित् शब्दः एव आकाशः इति वदन्ति तावदेव ओके तथा व्यापी इति अर्थः नैकात्मा इत्युक्ते एका एव आत्मा नास्ति बहवः आत्मानः सन्ति नैक कर्मकृत् एकमेव कर्म करोति इति नास्ति बहूनि कार्याणि इत्युक्ते कर्मणि करोति इति वत्सरः अस्मिन् एव प्राणियः सर्वे वसन्ति इति वत्सरः एकस्मिन् स्थाने सर्वे प्राणिनः वासं कुर्वन्ति तत् स्थानम् एषः भगवान् विष्णुः ओके एतत् न विस्मरामः वयं विष्णुसहस्रनाम पठन्तः स्मः किल अतः एतत् सर्वमपि विष्णोः एव नामानि इति कृत्वा ओके अन्यत् वत्सलः इत्युक्ते सः भक्तवत्सलः भक्तिषु वात्सल्येन भवति वत्सी इत्युक्ते वत्सानां रक्षकः रत्नगर्भः समुद्रसदृशः धनेश्वरः धनस्य प्रभुः ओके अग्रे गच्छामि वा धर्मगुप् धर्मकृद्धर्मी सदसत् अक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः अत्र श्लोके कुत्रचित् आरम्भे धर्मगुप् अस्ति कुत्रचित् आरम्भे धर्मकृत् अस्ति ओके पदद्वयमपि श्लोके अस्ति किन्तु अत्र धर्मगुप् इत्युक्ते तत्र धर्मं रक्षति इति धर्मगुप् इति भाव धर्मम् एषः रक्षति कथं पश्यतु संस्कृतस्य रक्षणम् इत्युक्ते किं धर्मस्य रक्षणम् इत्युक्ते किं वदन्तु मम कृते संस्कृतस्य रक्षणं करोतु इत्युक्ते कः अर्थः किं कुर्मः तर्हि संस्कृतस्य रक्षणं भवति संस्कृतभाषायाः रक्षणं कथं भवति ప్రాక్టీస్ కరణీయం అంటే ఇచ్చుతే అది మనం దాన్ని ఫాలో అవ్వాలి ప్రాక్టీస్ అంటే సంస్కృత్ యాజ్ ఎ లాంగ్వేజ్ ప్రాబ్లీ సపోజ్ టు టాక్ సపోజ్ టు రీడ్ సపోజ్ టు టాక్ ఇచ్చుతే సంభాషణేన సంస్కృతేన సంభాషణం కుర్మः तर्हि भाषा रक्षिता भवति किल तदा धर्मस्य रक्षणम् इत्युक्ते किं धर्माన్ని పాటించటం यस् धर्मस्य अनुसरणम् ओके अत्र तदेव वदति धर्मगुप् धर्मं रक्षति इत्युक्ते स्वयं धर्मं पालयति तस्मात् धर्मस्य रक्षणं भवति इति ओके धर्मकृत् अपि च सः धर्मं करोति ओके अतः धर्मकृत् स्वयं सः धर्मं कृत्वा दर्शयति अतः धर्मकृत् द्वयस्यापि अतः एव श्लोकेषु प्रथमं धर्मकृत् इति कुत्रचित् श्लोकेषु अस्ति
ధర్మం కరోతి అనంతరం ధర్మం రక్షతి అంటే ధర్మకరణేన ధర్మపాలనేన ధర్మస్య రక్షణం భవతి ఇది. ఓకే ఓకే. అతః కుత్రచిత్ శ్లోకే ప్రథమం ధర్మకృత్ ఇది శబ్దः అనంతరం ధర్మగుప్ ఇది శబ్దः अस्ति. ఓకే, కుత్రచిత్ एतत् पूर्वम् अस्ति. अनन्तरं धर्मी वयं वत्सी इत्युक्ते किं चिन्तितवन्तः? वत्सानां रक्षकः इति. धर्मी इत्युक्ते किम्? धर्माणां रक्षकः अपि च धर्मस्य आधारः इत्यपि अर्थः. आधारस्वरूपः इति. सत् असत् द्वयमपि एषः एव. एतत् पश्यतु. सत् इत्युक्ते सत् स्वरूपः, असत् इत्युक्ते असत् स्वरूपः अपि एषः एव. असत् इत्युक्ते किं? सत् इत्युक्ते किं? सत् इत्युक्ते एक्सिस्टेन्स्. यत् दृश्यते तत् सत् किल. असत् इत्युक्ते यत् न दृश्यते तदपि एषः एव. किं न दृश्यते? न दृश्यते चेत् कथं वक्तुं शक्यते? इतोपि वयम् अग्रे यदि शङ्कराचार्याणां भाष्यणं तत्र भाष्ये शङ्करभाष्ये किमस्ति इत्युक्ते शङ्करभाष्यः आरम्भतः वदन्ति जगत् सर्वं माया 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 इति वदति किल. ओके, अतः एतत् माया मध्ये यत् दृश्यते तत् सर्वम् असत् इति ते वदन्ति किल. वयं यत् वदामः, यत् वयं यस्मिन् वयं जीवामः तत् सर्वम् असत् इति. किन्तु तत् असत् अपि भगवान् एव. सत् अपि भगवान् एव, असत् अपि भगवान् एव. क्षरम् इति. क्षरम् इत्युक्ते सर्वभूतेषु सः निवसति. अक्षरम् इत्युक्ते तस्य नाशनं नास्ति. इत्युक्ते यस्य नाशनम् अस्ति तत्रापि एषः अस्ति, यस्य नाशनं नास्ति तत्रापि एषः अस्ति. एतत् ज्ञातव्यम्. अद्यैव कस्यचित् अलोक् पाण्डे इति कस्यचित् एकं भाषणमपि श्रुतवती. ओके, वी शुड् नाट् कर्स् द सिन्नर्. सः पापी, सः पापं कृतवान् इति कोपं कर्तुं भवतः अर्हता नास्ति इति वदति. किमर्थम् इत्युक्ते पापमपि आवश्यकम्, अतः भगवान् तत्र स्थापितवान्. सः पापं कृत्वा तस्मात् सः पुण्यं किम् इति जानाति. ग्राजुवल्ली तस्मिन् परिवर्तनं भवति. ओके, सः पापं कृतवान् इति तस्य निन्दनं न करणीयम् इति. यतः तदपि भगवतः एव कार्यम्. तत्र भगवान् किमर्थं तस्याः व्यक्तेः द्वारा तत्र पापकार्यं कारितवान् इत्युक्ते यदि पापं करोति तर्हि सः मन्दं परिवर्तनं भवति. तस्मिन् चेञ्ज् भगवान् स्वीकृत्य आनयति. अतः सः पापं कृतवान्. सः पापं कृतवान् इति यदि वयं वदामः, यः पापं न करोति सः वदति चेत् किमपि तस्य अहङ्कारः तावदेव. ओके, सः किमपि उत्तमः इति स्वयं चिन्तनम् इति वदन्ति. अत्र तादृशमेव अत्र प्रचलति. ओके, अक्षरम् अविज्ञाता इत्युक्ते यः जीवी, यः प्राणिनः सन्ति, ये प्राणिनः तेषु सः विलक्षणः भवति. ओके, सः एतेषु मिलित्वा न मिलितः एव अस्ति. ओके, अन्ते तं ज्ञातुं कष्टं. भगवान् कीदृशः इति ज्ञातुम् असाध्यमिति अविज्ञातः. ओके, तस्य ज्ञानं सुलभं नास्ति इति. सहस्रांशुः, अंशुः इत्युक्ते किरणानि, सूर्यस्य किरणाः इव यदि अस्ति किरणाः. सहस्रांशुः इत्युक्ते सहस्रकिरणस्वरूपः. विधाता, शेषः इत्यादि प्रपञ्च आधार वस्तूनां निर्माता. विधाता इत्युक्ते ब्रह्मा किल. सर्वेषामपि तत्र वस्तूनां निर्माणं सः कृतवान् इति. कृतलक्षणः, श्रीवत्सादि चिह्नानि धरति. सः भगवतः चिह्नानि स्वशरीरे
उत्तम चिह्नानि धरति इत्युक्ते तस्य दर्शनेन एषः भगवत्स्वरूपः इति यदा अतः न वक्तुं शक्नोमि इति मन्ये, यतः समयः भगवद्गीतायाः कृते वक्तव्यमस्ति किल। एतत् किमस्ति 1:50 एतदेव शङ्करभाष्यमपि दृष्ट्वा किञ्चित् वक्तुम् इच्छामि। यदा टी-द्वयं दृश्यते, अस्तु। धर्मगुप् इत्युक्ते धर्मं रक्षति। ओके, धर्म संस्थापनार्थाय संभवामि युगे युगे इति तस्य श्लोकः एव अस्ति इति शङ्करभाष्ये वदति। सः स्वयम् उक्तवान्, धर्मं स्थापयितुम् अहं पुनः पुनः आगच्छामि इति। ओके, अतः एषः धर्मगुप् इति। धर्मकृत् इत्युक्ते किं? धर्म अधर्मैः तस्य सम्बन्धं नास्ति चेदपि धर्मम् आचरति, तदेव किल। धर्मकार्याणि सः करोति। किमर्थं करोति? तस्य किं धर्मेण अधर्मेण भगवतः किं कार्यम् आवश्यकं वा? किमपि नास्ति, तस्य करणीयं किमपि नास्ति। तथापि ओके, धर्मरक्षणाय सः अपि धर्मकार्याणि करोति इति वदति। धर्मी इत्युक्ते धर्मस्य आधारः इति वयं पठितवन्तः। सत् इत्युक्ते सद्रूपः इत्युक्ते सः शाश्वतरूपः इति सत् इति। ओके, अत्रापि शङ्करभाष्यं दृष्ट्वा वदामि। सदेव सौम्या इदमग्र आसीत् इति उपनिषत् वाक्यमस्ति। अतः अत्र सः एव उक्तवान्, सदेव सौम्या इदमग्र आसीत्, सत् एव सौम्या इदमग्र आसीत्, सर्वत्र सत् यदस्ति तद् अहमेव इति सः स्वयं श्रुति उपनिषत् मध्ये उक्तवान् इति। ओके, सत् इत्युक्ते एक्सिस्टेन्स् इत्यपि चिन्तयितुं शक्यते, उनिकि इति। ओके, तदे ब्रह्मरूपः इति। असत्, ओके, असत् इत्युक्ते तदपि यद् नास्ति तदपि। वाचारम्भणं विकारो नामधेयं भूतभौतिक नाममात्रमेव, एतत् सर्वमपि असत् एव, अपरब्रह्मम् इति। सत् इत्युक्ते परब्रह्मम्, असत् इत्युक्ते अपरब्रह्मम् इति वदन्ति। ओके, इत्युक्ते यत् एतत् सर्वम् अस्माकम् अनावश्यकम् इति यत् वदन्ति तदपि भगवान् एव। वयं तदेव चिन्तितवन्तः इदानीं। पापं पुण्यं द्वयमपि भगवान् एव। तर्हि पापं किमर्थमस्ति? कदाचित् पापं करोति चेदेव पुण्यस्य वाल्यू ज्ञायते किल। तत्र तेषां स्तरः किल, ज्ञानग्रहणस्य शक्तिः। तदर्थं तद्वयमपि सः एव इति वदति। क्षरं सृष्टिदृष्टौ सृष्टि नश्वरः, सृष्टिनाशं भगवत् रूपः एव। नसि यः नश्यति इव अस्ति सः क्षरः। ओके, सः नश्यति इव यत् तदेव पूर्वं वयं चिन्तितवन्तः। क्षरस्वरूपमपि सः एव। यः नश्यति, यत् नश्यति तदपि भगवान् एव। अक्षरं यत् न नश्यति तदपि विष्णुः एव, तस्य स्वरूपः एव। अक्षरम् अपि अविज्ञाता, कर्तृत्वादि वासनाः तस्मिन् नास्ति। अविज्ञाता इति पदस्य अर्थं किम् इत्युक्ते, सः कार्यं करोति चेदपि तत् कार्यस्य प्रभावः तस्य उपरि न भवति। इत्युक्ते किं, यत्किमपि कार्यं कुर्मः तर्हि तस्मात् कार्यात् दुःखं वा भवति सुखं वा भवति किल। तत् द्वयस्य उपरि एषः भवति किल। अतः अविज्ञातः इत्युक्ते अतीतः। ओके, कार्यफलस्य अतीत्य अस्ति इति अविज्ञातः। कर्तृत्वादिवासनाः न सन्ति, सः कृतवान् तस्य कर्तृत्वं नास्ति। सः अहं कृतवान् इति भावनां विना सः करोति,
అతః అవిజ్ఞాతః. ఓకే, అసహస్రాంశుః సహస్రకిరణాः సంతి इति. येन सूर्यः तपति तेजनेद्धः इति वदन्ति. इत्युक्ते सूर्यः तपति इत्युक्ते काल्तु ఉంటాడు వేడివేడిగా. तपति इत्युक्ते इति शब्दस्य अर्थः. तदेव सहस्रांशुः इत्युक्ते. ओके, सहस्रकिरणाः इति. विधाता विशेषेण भूमिं धरति इति विधाता. अत्र ब्रह्मा इति एतत् महाभारते अस्ति, किन्तु शङ्करभाष्ये वदन्ति आदिशेषुः दिग्गजान् यदा स्थापयति तत् आदिशेषुः यः अस्ति सः भूमिं वहति किल. ओके, तदा विशेषेण धरति इति विधाता इति एकम् अर्थम् अत्र वदन्ति. स्पष्टं वा? किमपि कन्फ्यूजन् अस्ति वा? क्लियर् अस्ति किल? अनन्तरं कृतलक्षणः. अत्रापि चतुर्विधा एतस्य अस्ति इति वदन्ति. भूत भविष्यत् वर्तमानकालभेदाः न सन्ति तादृश चैतन्यस्वरूपः. द्वितीयं लक्षणम् इति शब्दस्य शास्त्रम् इति अर्थः. शास्त्रं प्रवर्तयति. वेदाः शास्त्राणि विज्ञानं एतत् सर्वं जनार्दनः అన్నియు జనార్దన నుండి పుట్టినవి. సర్వ పదార్థస్య సజాతీయ విజాతీయ హృదయమున శ్రీవత్సము అను చిహ్నము కలిగినవాడు. ఏతది ఆవశ్యకం. అహం కృత లక్షణ అనేటువంటిది ఇక్కడ తెలుగులో ఉన్నది చదువుతున్నాను. మీకు ఒకవేళ మామూలుగా కృత లక్షణ ఇది శబ్దస్య వయం కిమర్థం పఠితవంతః? శ్రీవత్సాది చిహ్నములను ధరించినవాడు. ఓకే, ఇది వయం పఠితవంతః. తత్ కిమితి అత్ర వదతి. తెలుగు मध्ये యదస్తి తత్ పఠామి పశ్యతు. 4 విధములైన గుర్తింపులు కలిగినవాడు. 1, భూత భవిష్యత్ వర్తమాన కాల భేదములు లేకుండా చైతన్య స్వభావము కలవాడు. ఓకే, తస్య చైతన్యస్య ప్రభా వర్తమాన కాలే ఏకరీత్యా భూతకాలే ఏకరీత్యా భవిష్యత్ కాలానుగుణం తస్య చైతన్యం న భవతి, స్థిరం చైతన్యం భవతి. లక్షణం అనగా శాస్త్రము. అంటే శాస్త్రమును ప్రవర్తింపచేసిన వాడు, అంటే శాస్త్రములను సృష్టించిన వాడు. ఓకే, శాస్త్రేషు ఏషః ఏవ అస్తి ఇతి. వేదాః శాస్త్రాణి విజ్ఞానం ఏతత్ సర్వం. తృతీయమస్తి సర్వ పదార్థములకు సజాతీయ విజాతీయ భేదములను ఏర్పరిచిన వాడు. అంటే సజాతీయం అంటే ఏదైనా ఒక వస్తువు ఉందనుకోండి, దానికి సంబంధించినవని సజాతీయాలు. ఓకే, కానివన్నీ విజాతీయాలు. ఓకే, ఏమన్నా ఇప్పుడు మనం చేసే వినాయక చవితి చేస్తే దానికి సంబంధించినవని సజాతీయాలు. ఓకే, అవి కానివన్నీ విజాతీయ పనులు అని. ఓకే, హృదయమునందు శ్రీవత్సము అనేటువంటి ఒక మచ్చ, ఒక గుర్తు కలిగినటువంటి వాడు అని. ఓకే, అద్య ప్రాయः స్థగయామి.